हाँ इदानी अभवत् दृश्यते अधुना दृश्यते अभवत् स्क्रीन् अपि दृश्यते. अस्तु इदानीं काव्यम् इति वदामः किल. काव्यम् इत्युक्ते किम् इति वक्तुं शक्यते वा? तत्र कश्चन वदति आनन्दो वै काव्यम् इति. तत्र श्रुतौ एव अस्ति. श्रुतिः इत्युक्ते किम्? वेदाः. यस्य पठनेन श्रवणेन अस्माकं हृदि आनन्दः जायते तदेव काव्यम् इति श्रुतौ अस्ति. अन्यः एकः कविः वदति शब्दार्थौ सहितौ काव्यम्. शब्दः तत्र शब्दश्च अर्थश्च सहयोगेन काव्यं भवति. तत् कारणेन एव अस्माकं हृदि आनन्दः जायते. अतः शब्दार्थौ सहितौ काव्यम् इति एकः कविः वदति. अन्यः कविः वदति रमणीयार्थप्रतिपादकः शब्दः काव्यम् इति. तत्र यैः शब्दैः केवलं शब्दः अर्थः च तेषां तयोः सहयोगेन एव काव्यम् इति न, यैः शब्दैः अर्थस्य रमणीयत्वम् अस्माकं हृदि स्फुरति तदेव काव्यम् इति अन्यः कविः वदति. इतोपि एकः कविः वदति वाक्यं रसात्मकं काव्यम्. यस्य काव्यस्य पठनेन श्रवणेन च रसः इति एकः विषयः उत्पद्यते तदेव काव्यम्. इतोपि अन्य लक्षणानि वदन्ति किन्तु अस्माकं कृते तदधिकं भवति अस्मिन् स्तरे. अतः तस्य चर्चाम् इदानीं वयं न कुर्मः. तदनन्तरं काव्यस्य प्रयोजनं किम्? किमर्थं काव्यं पठनीयम्? केवलम् आनन्दः एव वा? नास्ति. तत्र एकः वदति धर्मार्थकाममोक्षेषु वैलक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधु काव्यनिबन्धनम्. साधु काव्यनिबन्धनम् इत्युक्ते उत्तमं काव्यम्. तत्र धर्मः अर्थः कामः मोक्षः इति अस्माकं जीवनस्य पुरुषार्थाः. तत्र तेषु कलासु चतुष्षष्टिकलाः इति वदामः किल तेषु तत्र कीर्तिं ददाति, प्रीतिं मनसि आनन्दः जायते. अतः काव्यं काव्यस्य बहुविधप्रयोजनम् अस्ति इति एकः कविः वदति. अन्यः कविः वैलक्षण्यम् इत्युक्ते किम्? विलक्षणम् इत्युक्ते तस्य एकं प्रत्येकता अस्ति इति. अवगतं वा? आमाम्. अग्रे काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्ता सम्मिततया उपदेशयुजे. तत्र टङ्कणदोषः अस्ति,
कांता सम्मिततया उपदेशयुजे इति लेखनीयम्। काव्यस्य कारणे प्रयोजनं किं किं भवति इत्युक्ते यशः कीर्तिः प्राप्यते। कविः अत्यद्भुतकाव्यम्, इदानीं वयं कालिदासं अद्यापि कालिदासस्य गौरवेण तस्य विषये वदामः। किमर्थम्? अत्यद्भुतकाव्यं सः निर्मितवान् इति कारणात्, अतः कीर्ति। तदनन्तरम् अर्थकृते, पुरातनकाले कवयः राजाश्रये आसन्, ते अद्भुतं काव्यं लिखित्वा तस्य समीपं गच्छन्ति चेत् तेषाम् अर्थलाभः, इत्युक्ते तेषां जीवनयापने धनप्राप्तिः भवति। एवं तदनन्तरं व्यवहारविदे, व्यवहार इत्युक्ते इदानीं तु अस्माकं गृहे एव उपविश्य गूगल् मध्ये सर्वं ज्ञातुं शक्नुमः। पूर्वतनकाले तथा न आसीत्। कविः एव द्रष्टारः इति वदामः, सः सर्वस्य विश्वस्य वृत्तान्तं तस्य काव्ये लेखितुं शक्यते। अतः काव्यस्य पठनेन अन्यत्र कः कः आचारव्यवहारः अस्ति, सामान्यजनजीवनं कथं भवति, तत्सर्वं ज्ञातुं शक्नुमः। तदनन्तरं शिवेतरक्षतये इत्युक्ते अमङ्गलस्य नाशं करोति काव्यम्। अमङ्गलकरविषयस्य तस्य चिन्तनं, वयं किमपि कार्यं न कुर्मः चेत् किं भवति, अस्माकं मनसि सर्वदा अशुभविचाराः आगच्छन्ति किल, तादृशविचाराणां क्षतिः भवति। तदनन्तरं सद्यः परनिर्वृतये, अस्मिन् क्षणे बहु आनन्दः भवति किल, काव्यस्य पठनेन बहु आनन्दः जायते, तत्समये सर्वं वयं विस्मरामः। अतः तदनन्तरं काव्यं कार्यं कथं करोति इत्युक्ते कान्तासम्मिततया उपदेशयुजे, कान्ता कथं उपदेशं करोति, अत्यन्त प्रीत्या कथं कान्ता अस्माकं मार्गदर्शनं करोति, तादृशप्रीत्या काव्यं कार्यं करोति इति वदन्ति। तत्र अन्यदेकं विषयमस्ति, तदग्रे पश्यामः। तदनन्तरम् अन्यः कविः वदति चतुर्वर्गफलप्राप्तिः सुखात् अल्पधियामपि काव्यात् एव, यतः तेन तत्स्वरूपं निगद्यते इति। शास्त्राध्ययने शास्त्रादीनाम् अध्ययनं कुर्मः चेत् तस्य अध्ययनस्य कृते बहु सूक्ष्मदृष्टिः, सूक्ष्मधीः आवश्यकी। किन्तु अत्र किं भवति, अल्पधियामपि काव्यात् चतुर्वर्गफलप्राप्तिः भवितुं शक्यते इति एकः कविः वदति। तदनन्तरं वयं पुरुषार्थाः इति। महोदय, चतुर्वर्गफलप्राप्ति इत्युक्ते किं? एतदेव पुरुषार्थाः इति वदामः, पुरुषार्थाः धर्मार्थकाममोक्षः।
इत्युक्ते अस्माकं जीवने लक्ष्यः चतुर्विधः भवति, धर्मः, अर्थः, कामः, मोक्षः, अन्यत् सर्वं तस्मिन्नेव अन्तर्भूतः भवति इति अर्थः। तत्र किं भवति, वयं कान्तासम्मिततया उपदेशयुजे इति दृष्टवन्तः किल। अत्र मित्रसंहिता, प्रभुसंहिता, मित्रसंहिता, कान्तासंहिता इति त्रिविधसंहिता संहिताः इति वदामः। प्रभुसंहिता इत्युक्ते किम्? तत्र वेदाः सन्ति किल, वेदाः किं कुर्वन्ति? एवं सत्यं वद, धर्मं चर, एवं तत्र कमाण्ड् इति वदामः किल, एवं एतत् कार्यं करोतु, एतत् कार्यं न करोतु इति प्रभुः राजा इव आज्ञापयति। मित्रसंहिता इत्युक्ते इतिहासपुराणानि, तत्र वयं ज्ञातुं शक्नुमः अस्माकं जीवनं कथं यापनीयम् इति। तद् मित्रवत्, फ्रेंड, एज अ फ्रेंड इतिहासपुराणानि अस्माकं मार्गदर्शनं कुर्वन्ति। कान्तासंहिता इत्युक्ते तत्र काव्यानि एव, काव्यं किं करोति? कान्ता इव अस्माकं मार्गदर्शनं अत्यन्तप्रीत्या करोति। तदनन्तरं काव्यस्य प्रभेदाः, तत्र काव्यं द्विविधं, दृश्यकाव्यं, श्रव्यकाव्यम् इति। तत्र दृश्यकाव्ये, दृश्यकाव्ये रूपकम्, उपरूपकम् इति द्विविधम्। तत्र रूपकम् इत्युक्ते सामान्यतया आङ्ग्लभाषायां ड्रामा इति वदामः, किन्तु तत्र कः नायकः इत्युक्ते नायकस्यापि, धीरोदात्तनायकः, एवं चतुर्विधनायकाः सन्ति, तेषाम् आधारेण तदनन्तरं कीदृशः रसः तत्र, रसः इत्युक्ते नवरसाः वयं जानीमः किल, तत्र इत्यादीन् आधारीकृत्य रूपकस्य प्रभेदाः भवन्ति। कोऽपि वक्तुं शक्यते वा रूपकं तस्य प्रभेदाः के के इति? अस्तु, चिन्ता नास्ति। हास्यरसयुक्त, एवं नास्ति प्रहसनम्, तदेव प्रहसनं, हास्यरसयुक्तं, करुणरसयुक्तं, दयारसयुक्तं, तत्र प्रहसनं, डिमः, तत्सर्वम् आगच्छति। तदनन्तरम् उपरूपकम्, दशभेदाः सन्ति। हा वदतु महोदय, जानाति वा? प्रहसन, डिम्ब, नाटकं, प्रकरणं, भाणः, प्रहसनं, डिमः, व्यायोगः, समवकारः, वीथि, अङ्कः, ईहामृगः इति। हा, बहु सम्यक्। तावदेव उपरूपकम् इति अष्टादश, तत्रापि अष्टादश भेदाः सन्ति। श्रव्यकाव्ये गद्यं, पद्यं, चम्पूः इति त्रिविधम्। तत्र पद्यम् इत्युक्ते तत्र वृत्तनियमाः भवन्ति, छन्दः,
तदनन्तरं मालिनी वृत्तं एतत् सर्वं वदामः किल यत्र एतत् छन्दस्य उपयोगं कृत्वा काव्यस्य निर्माणं भवति तत् पद्यम् इति वदामः यत्र वृत्तनियमः नास्ति तत् गद्यम् इति वदामः गद्यम् इत्युक्ते प्रोस् इति वक्तुं शक्यते तदनन्तरं चम्पूः इत्युक्ते गद्यपद्यमिश्रणम् पुनः पद्यकाव्ये प्रभेदाः सन्ति महाकाव्यं खण्डकाव्यं मुक्तकम् इति महाकाव्यम् इत्युक्ते तत्रापि नियमाः सन्ति एतत् सरलं नास्ति महाकाव्यस्य निर्माणं कवयः बहु परिश्रमं कुर्वन्ति तत्र नवरसानां कथं तेषां दर्शनीयं नवरसानां नवरसः एव न तत्र एकः प्रमुखः रसः भवति अन्यः अन्य रसाः अत्र तत्र तत्र आगच्छन्ति एवं किन्तु कविः वाच्या न वदति एतत् अहम् अत्र एकम् एतदेव रसं प्रधानरसम् इति दर्शयिष्यामि एतत् सर्वं न वदति अस्माकं हृदि रसः उत्पन्नः भवति अस्तु खण्डकाव्यं तत्र तद् तदपि बहु सम्यक् भवति किन्तु महाकाव्यस्यैव अत्यधिकं विस्तृतं न भवति मुक्तकम् इत्युक्ते सुभाषितानि एतादृशानि एकैकः श्लोकः तत्र मौक्तिकं मुक्ता इति वक्तुं शक्यते तदनन्तरं काव्यस्य अध्ययनं कथं करणीयम् तत्र विशिष्य पद्यकाव्यानां कथं कुर्मः इत्युक्ते श्लोकस्य अध्ययनार्थं प्रथमं श्लोकस्य प्रत्येकपदस्य पदच्छेदः तदनन्तरं सन्धिः तदनन्तरं तस्य सामान्य अर्थः इत्युक्ते स्थूलार्थः कथं भवति इति तदनन्तरं वाक्यविश्लेषणं करणीयम् एतत्तु प्रथमस्तरः तदनन्तरम् अन्वयरचना इति शिक्षास्तरे भवन्तः पठितवन्तः तत्र किं भवति कथं आकाङ्क्षाक्रमेण श्लोकस्य अध्ययनं करणीयम् तत्र एकं श्लोकमस्ति कूजन्तं रामरामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् इति तत्र आकाङ्क्षापद्धत्या श्लोकस्य अध्ययनं कुर्मः चेत् प्रथमं किं स्वीकुर्मः तत्र क्रियापदं किम् अस्ति इति जानीमः वन्दे इत्यस्ति कः वन्दे प्रश्नः आगच्छति वदतु अहं कं वन्दे वाल्मीकिकोकिलम् अहं वाल्मीकिकोकिलं वन्दे अहं कीदृशं वाल्मीकिकोकिलं वन्दे
कूजन्तम् कूजन्तम् किं कूजन्तम् वाल्मीकि कोकिलामन्दे राम इति राम राम इति कीदृशं राम रामेति कूजन्तम् वाल्मीकि कोकिलं वन्दे मधुरं मधुराक्षरं मधुरं मधुराक्षरं कुत्र आरुह्य राम रामेति कुत्र आरुह्य मधुरं राम रामेति मधुरं मधुराक्षरं कूजन्तं वाल्मीकि कोकिलं वन्दे कविता शाखा एतदेव आकांक्षा पद्धत्या अन्वयरचना इति वदामः प्रतिपदार्थः अपि वयम् एतत् अत्र प्रतिपदार्थः अपि बहु मुख्यः अंशः तदनन्तरं व्याकरणांशाः इत्युक्ते के आगच्छन्ति इति पश्यामः चेत् तत्र तत्पूर्वम् अलङ्कारः छन्दः एतत् सर्वम् आगच्छन्ति तदनन्तरं व्याख्यानतः विशेषाम् अन्य अन्यव्याख्यान एकस्य काव्यस्य बहवः व्याख्यानाः सन्ति वयं किं कुर्मः एकस्य कवेः व्याख्यानं पठामः तदनन्तरम् अन्यस्य अन्यः कविः कथं तस्य व्याख्यानं करोति तस्यापि विचारं ज्ञातुं प्रयत्नं कुर्मः तदनन्तरं व्याकरणांशाः इत्युक्ते महोदय व्याख्यानार्थे इत्युक्ते टीका इत्युक्ते टीका एव टीका इत्युक्ते अस्माकं कालिदासस्य अधिकतया मल्लिनाथस्य एव व्याख्यानः अस्ति तदनन्तरम् अन्य कवयः अपि तस्य व्याख्यानं कृतवन्तः किन्तु प्रमुखतया वयं मल्लिनाथस्य एव पश्यामः एवं प्रथमं मल्लिनाथस्य पठित्वा तदनन्तरम् अन्य कवीनामपि पठामः तत्र व्याकरणांशाः इत्युक्ते सुबन्ताः प्रथमं सुबन्तं पश्यामः नामपदानि तत्र अन्तः इत्युक्ते नामपदस्य अकारान्तः वा इकारान्तः वा उकारान्तः वा एवं तदनन्तरं तस्य लिङ्गं पुंलिङ्गं वा स्त्रीलिङ्गं वा नपुंसकलिङ्गशब्दः वा तस्य विभक्तिः का कस्मिन् कस्यां विभक्त्यां पदानि तत्र उपयुक्तानि तदनन्तरं तस्य वचनम् एकवचनं वा द्विवचनं वा बहुवचनं वा तत्सर्वं ज्ञातुं शक्नुमः यदि कृदन्ताः अस्ति चेत् कृदन्तः अस्ति चेत् तत्र धातुः तस्य कृत् प्रत्ययः तस्य अर्थः कस्मिन् अर्थे तस्य प्रयोगं तत्र अभवत् इति इदानीं पठितवान् इत्यस्ति चेत् तत्र पठ् इति धातुः किल तस्य तवतु इति प्रत्ययः यः पठनं करोति अथवा कृतवान् इत्यर्थः किल एवम् एतत् सर्वं वयं काव्यस्य श्लोकस्य सम्यक् तस्य अध्ययनं कुर्मः चेत् एतत् सर्वं ज्ञातुं शक्नुमः तदनन्तरं तद्धितान्तः तत्र किं भवति प्रातिपदिकं तस्य तद्धितप्रत्ययः तस्य अर्थः कस्मिन् अर्थे प्रयुक्तः इदानीं रघोः वंशे जातः इति राघवः इति वदामः किल तदनन्तरं समासः तस्य विग्रहः कथं भवति यदि समास पदमस्ति चेत् तस्य विग्रहवाक्यं कथं भवति कस्य समासस्य नाम का नाम किम् एतत् सर्वं वयं
जानीमः। तत्रापि विशेषांशाः अन्यत्र द्रष्टुं शक्नुमः। तदनन्तरं पर्यायपदानि, पर्यायपदानि कुतः जानीमः इत्युक्ते अमरकोशः इति नामपदानां कोशः अस्ति। मेदिनी इति एकः कोशः अस्ति। तत्र उदाहरणार्थम् एवं तत्र इन्द्रस्य नामानि के इति तत्र यदि वयं मरुत्वान् इति तत्र श्लोके पश्यामः चेत् तस्य पर्यायपदानि कानि? इन्द्रो मरुत्वान् मघवा विडौजाः पाकशासनिः वृद्धश्रवाश्रुनासीरः पुरुहूतः पुरन्दरः इति इन्द्रस्य नाम। तत्र अमरकोशात् वयम् एतद् ज्ञातुं शक्नुमः। धीः इति पश्यामः चेत् बुद्धिर्मनीषाधिषणा धीः प्रज्ञा शेमुषीमती। तत्र धीः इत्यस्मिन् पदस्य पर्यायपदानि बुद्धिः मनीषा धिषणा धीः प्रज्ञा शेमुषी एतत् सर्वम् आगच्छति। एतत् सर्वं ज्ञातुम् अमरकोशस्य उपयोगं कुर्मः। महोदय, इतोपि प्रश्नमस्ति, अमरकोशं तथा मेदिनीकोशस्य व्यत्यासं का भवति महोदय? तत्र अमरकोशः अमरसिंहकविना कृतं। तत् किम्? एकं सर्वे म्यूट् मध्ये भवन्तु, किञ्चित् ध्वनिः आगच्छति। तत्र किं भवति इत्युक्ते अमरकोशः बहु सरलतया अमरसिंहकविना निर्मितम् निर्मितः। मेदिनी तत्पूर्वम् अन्यकोशाः अपि आसन्, तत्र अत्यधिक विस्तारः अस्ति, अतः तस्य स्मरणं किञ्चिदपि विषयस्य ज्ञानार्थं बहु यत्नः अधिकः भवति तादृशकोशेषु। अस्य अमरकोशस्य किं भवति इत्युक्ते सः बहु सरलतया अस्माकं कृते तत्र एव लिङ्गमपि वदति। तदनन्तरं तत्र यदि एकः पदः एकः एकं पदं तत्र स्त्रीलिङ्गे नास्ति इति चेत् सः अस्त्री इति वदति। अतः सारल्यम् अस्ति तत्र, इत्युक्ते अस्त्री इत्युक्ते तत्र पुंलिङ्गे भवति तत् पदं, नपुंसकलिङ्गे भवति किन्तु स्त्रीलिङ्गे नास्ति इति। तत्र सारल्यस्य कारणेन तत् बहु बहु जनाः अमरकोशमेव अधिकतया पठन्ति। अस्तु, अग्रे तिङन्ताः इत्युक्ते क्रियापदानि। तत्र किं किं जानीमः? पदस्य धातुः कः? तस्य लकारः, दश लकाराः सन्ति किल, तत् विषयं जानीमः। तदनन्तरं तस्य पुरुषः, प्रथमपुरुषः वा मध्यमपुरुषः वा उत्तमपुरुषः वा, तदनन्तरं तस्य वचनं किम्? एकवचनं वा द्विवचनं वा बहुवचनं वा, एतत् सर्वं जानीमः। तदनन्तरं प्रयोगः, तत्र कर्तरी प्रयोगः भवति, कर्मणि प्रयोगः भवति, भावे प्रयोगः अपि भवति। कस्य प्रयोगः अस्मिन् श्लोके अभवत्, अस्मिन् श्लोके अस्ति इति वयं ज्ञातुं शक्नुमः। तदनन्तरं निजन्ताः सन्ति चेत् ते कथं तेषाम् उपयोगं तत्र कविना कृतम्, एतद् विषयं जानीमः। सनाद्यन्ताः सन्ति चेत् तत्र धातुः, तस्य प्रत्ययः, तस्य अर्थः कः इति, तत्रापि विशेषांशाः विद्यन्ते सर्वं। तदनन्तरं मूलधातुः, इदानीं
डुपच पच धातुः अस्ति किन्तु तस्य मूल धातुः किम् अस्ति डुपच इति चकारस्य उपरि चंद्रबिंदुः आगच्छति गम धातुः अस्ति गमृ तत्र लृकारस्य वयं सामान्यतया लौकिक रूपेण न पश्यामः तत् सर्वं मूल धातौ भवन्ति अतः काव्यस्य पठनेन एतत् सर्वान् विषयान् वयं सम्यक् ज्ञातुं शक्नुमः तदनन्तरम् अव्ययानि तत्र अव्ययानि अपि सुबन्तानि एव तत्र कृदन्ताव्ययानि इति वदामः चेत् ता प्रत्ययः ल्यप् प्रत्ययः तुमुन् प्रत्ययः नमुल् एतत् सर्वम् एतत् सर्वं जानन्ति किल सर्वे ल्यप् तुमुन् एतत् सर्वं तत्र शिक्षास्तरे अपि आसीत् परिचयस्तरे अपि आसीत् इति मन्ये तदनन्तरं तद्धितान्त अव्ययानि अपि सन्ति तः चित् चन एतत् सर्वं तदनन्तरं इति कृदन्त न पठितम् न पठितं वा तस्य विषये वदामः चिन्ता नास्ति तदनन्तरं अलङ्कारः इति वदामः किल अलङ्कारः इत्युक्ते किम् इदानीं वयं एतत् सर्वं सर्वान् विषयान् तेषां चर्चां कृतवन्तः किल तत्र एतत् सर्वम् आश्रित्य श्लोकान् पठामः किन्तु काव्याध्ययनार्थम् अलङ्कारं प्रथमतया वयं पठामः तदनन्तरं किञ्चित् छन्दः तस्य विषयं ज्ञात्वा तदनन्तरं काव्याध्ययनं कुर्मः चेत् अस्माकं तत्र आनन्दः इतोपि अधिकः भवति अतः अलङ्कारस्य पठनं कुर्मः इदानीम् अलङ्कारः इत्युक्ते किम् अलङ्क्रियते इत्युक्ते आभूषणं काव्यस्य आभूषणं यथा वयं बहिः गच्छामः तत्समये सम्यक् अलङ्कृत्य सम्यक् आभूषणं धृत्वा उत्तमवस्त्रान् अपि धृत्वा एव बहिः गच्छामः किल तथा काव्यस्यापि सौन्दर्यवर्धनार्थं कवयः एतानि आभूषणानि स्वीकुर्वन्ति तेषां नाम अलङ्कारः इति तत्र शब्दतः अर्थतः वा काव्यस्य सौन्दर्यं वर्धयति तत्र अलङ्कारः इत्युक्ते किञ्चित् अन्यः इति न तत्र तादृश पदाः तत्र के यानि पदानि सन्ति तेषामेव उपयोगं कृत्वा काव्यस्य सौन्दर्यम् अत्यद्भुतरीत्या वर्धयन्ति तत्र अलङ्काराः इत्युक्ते तत्र द्विविध अलङ्काराणां विषये वयं चर्चां कुर्मः तत्र शब्दालङ्कारः अर्थालङ्कारः इति द्विविधम् शब्दालङ्कारः इत्युक्ते शब्दसौन्दर्यस्य वर्धनं भवति तत्र शब्दः एव बहु सुन्दरतया तस्य शब्दस्य एव उपयोगं कृत्वा काव्यस्य वर्धनं
कुर्वन्ति कवयः। तत्र शब्द सौंद शब्दालंकारस्य पुनः अनुप्रासः यमकः इति द्विविध प्रभेदाः प्रभेदौ द्रष्टुं शक्यते। अर्थालंकारे अर्थालंकारे रूपकः उपमा रूपकं तदनन्तरं श्लेषः अर्थान्तरन्यासः अतिशयोक्तिः इत्येव अस्माकं स्तरे पठनीयम्। अधिकतया नास्ति अत्र अस्मिन् स्तरे। तत्र किम् अभवत् इत्युक्ते अलङ्काराः केवलं तत्र भरतमुनिना नाट्यशास्त्रे केवलं त्रयः अलङ्काराः सन्ति इति उक्तम्। प्रथमम् अलङ्कारस्य विषयस्य चर्चां वयं भरतमुनेः नाट्यशास्त्रे एव पश्यामः। सः उक्तवान् के तत्र त्रयः अलङ्काराः सन्ति इति। तदनन्तरं दण्डी इति कविः आगतवान्। सः काव्यादर्शः इत्यस्मिन् ग्रन्थे पञ्चत्रिंशत् अलङ्काराणां विवरणं दत्तवान्। तदनन्तरं मम्मटः इति कविः एकषष्टि अलङ्कारान् उक्तवान्। काव्यप्रकाशः इति तस्य ग्रन्थः। तदनन्तरं जयदेवः इति कविः एकाधिकशत तम अलङ्काराः सन्ति इति उक्तवान्। तदनन्तरम् अप्पय्यदीक्षितः इति प्रसिद्धः आलङ्कारिकः एकविंशत्यधिकशततम अलङ्कारान् विवृतवान्। तस्य ग्रन्थः कुवलयानन्दः इति। जयदेवस्य ग्रन्थः चन्द्रालोकः इति। अत्र वयम् एतत् ज्ञातुम् आवश्यकं तत्र अलङ्कारः सूक्ष्मदृष्ट्या एते सर्वे अलङ्कारस्य अध्ययनं कृतवन्तः। किन्तु तत्रापि मतभेदाः भवन्ति। तत्र जगन्नाथपण्डितः इति आसीत्, सः शाहजहान् तस्मिन् समये तस्य कालः, सः एतत् सर्वान् एते पूर्वतन कवयः किं किम् उक्तवन्तः तत् सर्वं वीक्षिप्य तस्य एव मतं स्थापितवान् अलङ्कारशास्त्रे। रसगङ्गाधरः इति बृहत् ग्रन्थमपि लिखितवान् सः। अतः तत्र बहु मतभेदाः भवन्ति, किन्तु अस्माकं कृते तत्सर्वम् आवश्यकं नास्ति। अद्य वयम् अनुप्रासः इत्युक्ते किम् इति पश्यामः। तत्र शब्दसाम्यं वैषम्ये अपि स्वरस्य यत् इति तस्य लक्षणं वदन्ति। इत्युक्ते व्यञ्जनानाम् आवृत्तिः अनुप्रासः। एतदेव व्यञ्जनानाम् आवृत्तिः अनुप्रासः, तस्य सम्यक् ज्ञातव्यम्।
तस्य उदाहरणार्थं प्रसिद्ध श्लोकः अस्ति किल विनायकस्य मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासि लोकरक्षकं तत्र मुदाकरात् तत्र मोदक मकारस्य तदनन्तरं ककारस्यापि आवृत्तिः भवति तदेव अनुप्रासः इति वदामः अस्य श्लोकस्य पठनेन अथवा श्रवणेन अपि बहु आनन्दः जायते अस्माकं मनसि एतस्य आनन्दस्य किं कारणम् इति चिन्तयामः चेत् तत्र शब्दालङ्कारः अस्ति इत्येव कारणम् अन्यत् किमपि नास्ति तत्र पुनः पुनः वर्णानाम् अथवा व्यञ्जनानाम् आवृत्तिः यत्र भवति तेन काव्यस्य सौन्दर्यं वर्धते अनुप्रासे पुनः तत्र अधिक भेदाः सन्ति किन्तु वयं भेदद्वयं पश्यामः तत् किम् इत्युक्ते छेकानुप्रासः वृत्त्यनुप्रासः इति भेदद्वयं वयं पश्यामः तत्र छेकः इत्युक्ते व्यञ्जनसङ्घस्य सकृत् साम्यम् अनेकधा इत्युक्ते रिपिटिशन् आफ् वन् सेट् आफ् कान्सोनेण्ट्स् ओन्लि वन्स् एवं तत्र व्यञ्जनसमुदायस्य इत्युक्ते समानवर्णयोः समानक्रमेणापि समान पुनः वदामि व्यञ्जनसमुदायस्य समानवर्णयोः समानक्रमेण एकवारम् एकवारम् आवृत्तिः दृश्यते सः छेकानुप्रासः तत्र उदाहरणं पश्यामः चेत् चिन्तयामि हरिमेव सन्ततं मन्दमन्द हसिताननाम्बुजं तत्र चिन्त तदनन्तरं सन्त तत्रापि तस्य एकवारं पुनः आवृत्तिः अभवत् तदनन्तरं मन्दमन्द तत्र द इति आगतं किल एवम् एतदेव छेकानुप्रासः केवलम् एकवारम् अहं पुनः वदामि तत्र रिपिटिशन् यद् भवति तत् एकवारमेव भवति व्यञ्जनसमुदायस्य समानवर्णयोः समानक्रमेण एकवारम् आवृत्तिः दृश्यते सः छेकानुप्रासः तत्र न्त चिन्त सन्त तत्र नकारतकारयोः एकवारं पुनरावर्तनम् भवति दृश्यते मन्दमन्द इत्यत्र अपि न्द तस्य पुनरावृत्तिः महोदय अत्र छेकानुप्रासः इति शब्दं योजितम् किन्तु एकानुप्रासः अपि भवति वा एकानुप्रासः इति न तत्र कविन कवयः किञ्चित् कारणेन तत्र छेकानुप्रासः इति दत्तवान् तस्य नाम दत्तवन्तः तदेव वयं पठामः अस्तु एकः प्रश्नमस्ति काव्यसम्बन्धः पदलालित्य इति कानिचन एक्स्पर्ट्स् वदन्ति
पदलालित्य इत्युक्ते एक्साक्ट मीनिंग पदला तत्र वदन्ति किल दण्डिनः पदलालित्यम् इति दण्डी इति कविः आसीत् किल सः क्लिष्ट पदानां प्रयोगं न करोति बहु प्रख्यात पदानां एव उपयोगं करोति अतः किं भवति इत्युक्ते अस्माकं सारल्यं भविष्यति पठने तस्य पठने अवगमने च सारल्यं भवति तदेव पदलालित्यं ललितपदानां सुलभपदानाम् अथवा प्रख्यातपदानां सुलभावगमनार्थम् एवं यदि वयं नैषधीयचरितं पठितुं प्रयत्नं कुर्मः तत्र बहु क्लेशः भवति किमर्थम् इत्युक्ते कविः तस्य पाण्डित्यं सर्वं तत्र दर्शयति तत् पठने अधिक कोशाः अधिक व्याख्यानाः तेषां उपयोगेन एव वयं किञ्चित् अर्थं ज्ञातुं शक्नुमः नैषधीयचरिते किन्तु दण्डी कविः यत् तस्य काव्यमस्ति तत्र बहु सारल्यमस्ति पठने क्लिष्टता न भवति एवम् अस्तु इदानीं वृत्त्यनुप्रास अनुप्रासस्य भेदद्वयमस्ति किल छेकानुप्रासः वृत्त्यनुप्रासः इति तत्र छेकानुप्रासस्य विषये वयं ज्ञातवन्तः इदानीं वृत्त्यनुप्रासः इत्युक्ते किम् इति पश्यामः तत्र अनेकस्य एकधा साम्यम् असकृत् वापि अनेकधा एकस्य सकृदप्येषः वृत्त्यनुप्रासः उच्यते तत्र अस्य विषये अधिकचिन्तां न कुर्वन्तु तत् केवलं दत्तं तत्र तत्र अर्थः किम् इत्युक्ते व्यञ्जनसमुदायस्य क्रमभेदेन आवृत्तिः बहुवारम् आवृत्तिः एकस्य व्यञ्जनस्य वा आवृत्तिः तदेव वृत्त्यनुप्रासः इत्युक्ते रिपीटेड् रिपिटिशन् आफ् कान्सोनेण्ट् काम्बिनेशन्स् मेनि टैम्स् तत्र छेकानुप्रासे केवलम् एकवारम् आगच्छति अत्र किं भवति इत्युक्ते बहुवारम् आगच्छति अवगतं वा उदाहरणं पश्यामः नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् इत्यस्ति अचिन्त्यरूपमन्तहीनमन्तक मन्तराय कृन्तनम् निरन्तरे एवम् आगच्छति किल तत्र नितान्तकान्तदन्तकान्तिमन्तकान्त तत्र बहुवारं तस्य नकारतकारस्य संयोगः बहुवारं तत्र दृश्यते तत्र का इत्यस्ति किल तस्यापि बहुवारं दृश्यते ककारस्यापि एतदेव वृत्त्यनुप्रासः तत्र शब्दसौन्दर्यम् अद्भुतमस्ति किल तद् पठित्वा एव तदनन्तरं श्रुत्वा अपि अस्माकं कृते बहु बहु आनन्दः जायते तस्य कारणेन एव वयं अलङ्काराः किमर्थं मुख्याः काव्यशास्त्रे इति ज्ञातुं शक्नुमः अनन्तरं मुदाकरं चेकानुप्रासः तत्र चिन्तयतु महोदये एकवारं लिखित्वा पश्यतु एकस्य व्यञ्जनसङ्घस्य कति वारम् आगच्छति तद् बहुवारम् आगच्छति चेत् तत् वृत्तिः अनुप्रासः वृत्तेः अनुप्रासः
आवृत्तिः बहुवारं भवति तदेव आवृत्तिः बहुवारं आगच्छति चेत् वृत्त्यनुप्रासः एकवारं आगच्छति चेत् चेकोप्रः अवगतं वा तत्र क्लिष्टता नास्ति किल इदानीं यमकम् इति विषयं पश्यामः सत्यर्थे पृथगर्थायाः स्वरव्यञ्जनसंहतेः क्रमेण तेनैव आवृत्तिः यमकं विनिगद्यते इत्युक्ते यत्र शब्दाः श्रोतुं सदृशाः किन्तु अर्थः भिन्नः तत्र यमकालङ्कारः इति वदामः तत्र कश्चन श्लोकं वक्तुं शक्यते वा शब्द सदृश इत्युक्ते एकमेव शब्दं बहुवारं आगच्छ अथवा द्विवारम् आगच्छति तादृश श्लोकं जानन्ति वा कोऽपि अस्तु चिन्ता नास्ति अहमेव वदामि तत्र शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात् तत्र शारदा शारदा इति द्विवारम् आगतं वदना वदना इति द्विवारम् आगतं सर्वदा सर्वदा इति द्विवारं सन्निधिं सन्निधिम् इत्यपि द्विवारम् अर्थः समानः वा नास्ति तत्र प्रथमं शारदा इति वदामः चेत् देवी शारदा या शारदादेवी अस्ति तस्याः विषये वयं वदामः इति अर्थः तदनन्तरं शारदाम्भोजवदना इत्यस्ति तत्र शारदा इत्युक्ते शरदः इदं शारदम् इत्युक्ते शरत्कालसम्बद्धम् तत्र शारदाम्भोजवदना इत्युक्ते शरत्काले मेघाः वृष्टेः अनन्तरं वर्षाकालस्य अनन्तरं शरत्कालः भवति तस्मिन् समये मेघाः न दृश्यन्ते आकाशे तत्समये सूर्यस्य किरणाः सम्यक् कमलं विकसितुं बहु सम्यक् सूर्यकिरणाः आगच्छन्ति तत्र सूर्यप्रकाशः सम्यक् भविष्यति इति कारणात् कमलम् अद्भुतरीत्या विकसति तत्र शारदाम्भोजवदना इत्युक्ते शरत्कालस्य अम्भोजम् अम्भोजः इत्युक्ते कमलं कमलसु शरत्कालस्य विकसितकमलस्य इव मुखं यस्याः इति शारदाम्भोजवदना इति वदामः तत्र वदनाम्बुजे इत्युक्ते अस्माकं मुखकमले अस्माकं मुखे सर्वदा सर्वत्र तदनन्तरम् अन्यः सर्वदा इत्यस्ति किल तत्र सर्वं ददाति इति सर्वदा सन्निधिं सन्निधिं तस्याः उपस्थितिः कस्याः उपस्थितिः शारदायाः उपस्थितिः तत्र पुनः सन्निधिं तत्र शारदायाः सन्निधिः इत्युक्ते शारदा निधिः निधिः शारदायाः निधिः इत्युक्ते किं वाक्सम्पत् शारदायाः वाक्सम्पत् यदस्ति तत् अस्माकं मुखकमले इत्युक्ते अस्माकं वाक्सम्पत् भवतु अस्माकं पदसम्पत् वर्धताम् इति अर्थः तत्र
बहु सुन्दरं सुन्दरः श्लोकः किल अवगतं वा पुनरेकवारं वदामि वा आं महोदय पुनरेकवारं महोदय वदना वदना इति शब्दे योजिता तत्र भेदः न ज्ञातवन्तः तदेव शारदाम्भोजवदन तत्र एकं एकत्र शारदायाः मुखकमलं तस्य वर्णनमस्ति अस्माकं वदनाम्भुजे इत्युक्ते वदनाम्भुजे इत्युक्ते अस्माकं वाक् मुखकमले इत्युक्ते अस्माकं वाणी तदेव तत्र प्रथम शारदा इत्युक्ते सरस्वती सरस्वत्याः विषयः अत्र उक्तः इति देवी शारदा शारदाम्भोजवदना शरदः इदं शारदम् इत्युक्ते शरत्कालः शरत्कालः इत्युक्ते किं भवति कवयः वदन्ति वृष्टेः अनन्तरं वर्षाकालस्य अनन्तरं वृष्टिः स्थगितः स्थगिता तत्र मेघाः अपि अपगताः तत्समये आकाशः मेघरहितः बहु सुन्दरतया दृश्यते शरत्काले आकाशः तत्समये किं भवति तत्र सूर्यकिरणाः मेघरहितः आकाशात् मेघरहितात् आकाशात् सूर्यकिरणाः सम्यक् कमलं स्पृष्ट्वा कमलस्य विकसनम् अद्भुतं भवति तदा किं वदन्ति कवयः शारदाम्भोजवदना इत्युक्ते शरत्काले मेघाः न भवन्ति किल तादृशसमये सूर्यप्रकाशः सम्यक् भवति इति कारणात् कमलं सम्यक् विकसति तादृशकमलस्य इव शारदायाः वदनम् अस्ति शारदा शारदाम्भोजवदना अम्भोजवदना इत्युक्ते कमलवदना कमलमिव तस्याः मुखम् अस्ति इति वदनाम्भुजे इत्युक्ते अस्माकं मुखकमले सर्वदा अम्भोजवदना इति विशेषणं तदेव शारदायाः तत्रापि अम्बुज अपि कमलम् अम्बुज अम्बस् इति जलस्य पर्यायपदमस्ति किल तत्र वेदस्य अपि एकः मन्त्र अम्बस्य पारे भुवनस्य मध्ये नाकस्य पृष्ठे महतो महीयान् इत्यागच्छति किल तदेव अस्तु सर्वदा सर्वत्र पुनः सर्वदा आगतं तत्र सर्वं ददाति इति सर्वदा का सर्वं ददाति शारदा देवी शारदा सर्वं ददाति अस्माकं सन्निधिं क्रियात् तत्र प्रथमं सन्निधिम् इत्युक्ते अस्माकं समीपे उपविशतु भवत्याः उपस्थितिः अस्माकं समीपे भवतु अन्यः सन्निधिम् इत्यत्र पुनः सन्निधिम् इत्यागतं किल तत्र शारदायाः निधिः यदस्ति निधिः इत्युक्ते वाक्सम्पत् तत् वाक्सम्पत् अस्माकं मुखकमले वसतु भवतु अथवा अस्माकं पदसम्पत् वर्धतां वयं सम्यक् वक्तुम् अस्माकं वाक् पटुत्वं
वर्धताम् इति तत्र प्रार्थना अस्ति. अवगतं वा? हां महोदय. बहु सम्यक् महोदय, धन्यवादाः. तत्र कवयः बहु किम् इति वदामः, कवयः बहु सम्यक्तया एतत् सर्वं कृतवन्तः. वयं केवलं तत्सर्वं पठित्वा आनन्दम् अनुभवितुं शक्नुमः. शारदायाः तत्र तस्याः एतद् अस्ति अनुग्रहः अस्ति चेत् वयमपि कवयः भवितुं शक्नुमः इति वदामः किल. अतः शारदायाः तत् एतदर्थम् अनुग्रहार्थं वयम् अधिकपरिश्रमं कुर्मः इति. अस्तु, इदानीम् अद्य एतदेव अलम् इति अहं चिन्तयामि. अधिकं वदामि चेत् पुनः क्लेशः भवति. महोदय, दृश्यं श्रव्यं कः भेदः? तत्र पूर्वतनकाले किम् आसीत्, अद्य तु सर्वं वयं द्रष्टुं शक्नुमः. पूर्वतनकाले एवं न आसीत् किल, किल दृश्यमाध्यमम् इति न आसीत्. साक्षात् ते तत्र गत्वा नाटकानि पश्यन्ति एवमेव. तत् समये किम् अभवत् इत्युक्ते, अधिकतया श्रव्यकाव्यमेव ख्यातः आसीत्. कथाकालक्षेपमिव, कथाकालक्षेपः अथवा काव्यपठनमपि. कोऽपि पठति चेत् सर्वे शृण्वन्ति किल. एवम् एकः प्रश्नः अपि अस्ति. रूपकं एक संख्या दश इति संख्या, दशविधरूपकाणि. ओ, दशविधरूपकाणि. तत्र किम् इत्युक्ते, नाटकं, प्रकरणं, डिमः, व्यायोगः, समवकारः, वीथि इति दशविधरूपकाणि सन्ति. एवं नाटकम् इत्युक्ते तत्र बहु अङ्कानि भवितव्यम्. एकाङ्कः इत्युक्ते तस्य नाम भिन्नं. तदनन्तरं व्यायोगः, तत् व्यायोगस्य विषये वयं भासकवीः बहुविध नाटकानि रचितवान्. चतुर्दश नाटकानि रचितवान् रामायणम् आधारीकृत्य, तदनन्तरं महाभारतम् आधारीकृत्य बहु अद्भुतनाटकानि तत्सर्वं. तत्र मध्यमव्यायोगः इति तस्य नाममेव दत्तं, व्यायोगः. एवं महोदय, यमकम् अस्ति, यमकं तत्र शब्दः समीपः एव अस्ति वा? इट् शुड् बि क्लोस् आर् शुड् बि फार् अवे? इट् केन् बि. एवम् एवं नास्ति, तत्र पदस्य आवृत्तिः. धन्यवादः महोदये. महोदये, रूपकं मध्ये वीथिः अस्ति न? वीथिः इत्युक्ते मार्गः इति मन्ये, तर्हि कथं? तत् प्रायशः अहं चिन्तयामि, तत्र वीथि, तत्र केचन नाटकाः सभायां इत्युक्ते मञ्चे, रङ्गमञ्चे दर्शयितुं न शक्यन्ते. वीथीनाटकाः सन्ति किल, तादृशनाटकानि, तादृशनाटकम् इति अहं चिन्तयामि. अस्तु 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 अस्तु, ज्ञातवती, धन्यवादः. अस्तु, इदानीं समापयामः वा? आम्. अस्तु, अस्य किञ्चित् प्रश्नाः सन्ति चेत्
पुनः अभ्यासवर्गे प्रश्नानां उत्तरं दास्यन्ते अस्माकं कार्यकर्तारः उपशिक्षकाः तदनन्तरम् अग्रिमकक्ष्यायां किञ्चित् समासस्य विषयमपि पठामः तथा किं भविष्यति इत्युक्ते सर्व अन्यविषयान् ज्ञात्वा तदनन्तरं वयं काव्याध्ययनं कुर्मः चेत् काव्यस्य इतोपि आनन्देन पठितुं शक्नुमः गृहकार्यं किं गृहकार्यं प्रेषयिष्यामः तत्र अहं चिन्तयामि अद्य पठितवन्तः किल अनुप्रासः तदनन्तरं यमकम् इति तस्य किञ्चित् अन्वेषणं कर्तुं शक्यते वा इति चिन्तयन्तु नूतनश्लोकाः अन्वेषणं कृत्वा तत्र किं किम् कस्य वर्णस्य आवृत्तिः भवति पदस्य आवृत्तिः भवति वा तस्य अर्थः कः इति वक्तुं शक्यते वा तत्सर्वं प्रयत्नं कुर्वन्तु अन्य गृहकार्यमपि वयं प्रेषयिष्यामः महोदय धारा प्रेषयतु उपस्थिति धारा नास्ति उपस्थिति नूतन किं महोदय न अवगतम् उपस्थिति धारा महोदय वर्गस्य रेकॉर्डिंग अपि उपलब्ध अस्ति पुनस्मरणाय ध्वनि आगच्छति किञ्चित् सम्यक् न श्रूयते वदतु महोदय ध्वनि आगच्छति किञ्चित् सम्यक् न श्रूयते इदानीं श्रूयते वा आम् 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 अस्तु सर्वं प्रेषयिष्यामः चिन्ता मास्तु सम्यक् अभ्यासं कुर्वन्तु अग्रिमकक्ष्यायां मेलिष्यामः सर्वे सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ धन्यवादः।